श्रीसीतारामस्तोत्रम् अयोध्यापुरणीतारं मिथिला पुरनायिकां राघवानामलङ्कारं वैदेहानामलङ्क्रियां रघूनां कुलदीपं शानिमीनां कुलदीपिकां सूर्यवं स समुद्भूतं पुत्रं दशरथस्यात्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदि गर्भोदितां स्वयं पुण्डरीकविशालाक्षां स्फुरदिन्दीवरेक्षणाम् चन्द्रकान्ताननं भोजं चन्द्रबिम्बोपमाननं मत्तमातङ्गगमनं सवधूगतां चन्दनार्द्रभुजामध्यं कुङ्कुमार्द्रकुशस्थलीं चापालं कृतहस्ताब्जं पद्मालं कृतपाणिकाम् शरनागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्त्रवस्त्रभूषणम् अनुक्षणं कटाक्षाभ्याम् अन्योन्ये क्षणकाङ्क्षिनौ अन्योन्यसदृसाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यद्यकृतार्थताम् अनेन स्तौति यः सुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः एवं श्रीरामचन्द्रस्य जनक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदम् एः पठेत् प्रातरुत्ताय सर्वान् कामान् अवाप्नुयात् इति हनुमत्कृतसीतारामस्तोत्रं सम्पूर्णम्